सञ्जय उवाच। इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः। आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। सञ्जयः उवाच। इति अर्जुनं वासुदेवः तथा उक्त्वा स्वकं रूपं दर्शयामास भूयः। आश्वासयामास च भीतम् एनं भूत्वा पुनः सौम्य वपुः महात्मा। सञ्जय उवाच। सञ्जय उवाच। इत्यर्जुनं वासुदेवस्तथोक्त्वा। इत्यर्जुनं वासुदेवस्तथोक्त्वा। स्वकं रूपं दर्शयामास भूयः। स्वकं रूपं दर्शयामास भूयः। आश्वासयामास च भीतमेनम्। आश्वासयामास च भीतमेनम्। भूत्वा पुनः सौम्य वपुर्महात्मा। भूत्वा पुनः सौम्य वपुर्महात्मा। इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः। इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः। आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा।